நான் விவரணம் பண்ணுறேன். உபநீத தத்தாதி விஷயக்கத்வம் உபநீத தத்தாதி விஷயக்கத்வம் யதா பிரத்யபிஜ்ஞாத்மகே घटो नास्ति ஒரு உதாரணம். சுரபிச்சந்தனம் இத்தியாது பிரத்யக்ஷே உபநீத பானம். ஒரு ஏகம் संस्कृते சொன்னோமா, ஏகம் தாவது பிரத்யக்ஷ ஞானம் வித்யते. तस्मिन् प्रत्यक्ष ज्ञाने कश्चन अंशः उपनीतः भवेत्. कथम्? इदानीं तावत् पुरतः पश्यति, पुरतः किमपि नास्ति. किमस्ति इत्युक्ते अभावः अस्ति इति वदति. अभावः अस्ति, साक्षात् अभावः अस्ति. अभावविषयकज्ञानं साक्षात् केवल अभावविषयकज्ञानं कदापि न भवति. यदि अभावः तर्हि कस्य अभावः इति वक्तव्यम्. एवञ्च घटाभावः नास्ति इति वक्तव्यम्. तर्हि तस्मिन् अभावे प्रतियोगी कः अस्ति? घटः अस्ति. एवञ्च घटप्रतियोगिकः अभावः इति ज्ञानं भवति. अवगतं वा? घटप्रतियोगिकः अभावः इति एवं रीत्या ज्ञानं भवति. अस्मिन् ज्ञाने इदं कीदृशं ज्ञानम् इत्युक्ते प्रत्यक्षं ज्ञानम्. अभावविषयकप्रत्यक्षज्ञानं जातम्. एवमेव अङ्गीक्रियते. तद् अङ्गीकर्तुं शक्यते वा इति अन्यः विषयः, तत् त्यजामः. कथं वा अभावेन साकम् इन्द्रियस्य सन्निकर्षः भवति, तद् अन्यैः शास्त्रकारैः पृच्छ्यते, तस्य समाधानं तत् त्यजामः. इदानीम् एतत् पङ्क्त्यनुरोधेन मया पाठनं कर्तव्यं. पुरुजिदा? एवञ्च इदानीम् अभावविषयकज्ञानं जातं, तच्च ज्ञानं प्रत्यक्षज्ञानं. परन्तु सा केवल अभावविषयकज्ञानं न भवति, तत्र प्रतियोगिज्ञानम् अपेक्षते. कस्य अभावः इति पृष्टे घट अभावः. तर्हि घटप्रतियोगिकः अभावः भवति वा न वा? भवति. इदानीं पश्यतु, तत्र घटाभावः इति वदामः किल, तत्र घटपदार्थः नास्ति. तर्हि इदानीं ज्ञानं जातं. कीदृशं ज्ञानं? प्रतियोगशब्दं त्यजामः, स्वारस्यं न भवति. घटाभावविषयकज्ञानं. किं? घटाभावविषयकज्ञानं प्रत्यक्षज्ञानम्. अस्मिन् ज्ञाने अभावः इति अयम् अंशः तावत् प्रत्यक्षस्य विषयः. परन्तु घटांशः विद्यते किल, सः प्रत्यक्षविषयः नास्ति किल. यदि सः प्रत्यक्षविषयः स्यात् तर्हि घटाभावः न सिद्ध्येत्. एवञ्च तत्सर्वं त्यजतु. प्रश्नः कः इत्युक्ते, इदं प्रत्यक्षज्ञानम् इति वदसि, तस्मिन् ज्ञाने अभावः इति अयमेव अंशः प्रत्यक्षस्य विषयः भवति. घटः इति अयम् अंशः तावत् विषयः न भवति. परन्तु कथं सम्पूर्णज्ञानं किमित्युच्यते? प्रत्यक्षज्ञानम् इति उच्यते. कथम् एतद् घटते इति प्रश्नः. तदानीं वदति, घटांशः तावत् उपनीतः. उपनीतः नाम अस्माभिः अस्माकं संस्कृतेन तावत् यः अविद्यमानः पदार्थः अस्माकं बुद्ध्या नीतः समीपं. किं कारणं, किमर्थं तस्य उपनयनम् इत्युक्ते केवल अभावस्य सिद्धिः न भवति. सामान्यतया एवञ्च तत्र प्रतियोगिज्ञानम् आवश्यकमिति कृत्वा अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणम् इति विद्यमानत्वात्, कार्यं प्रति कारणस्य आवश्यकत्वात् तदानीं कार्यम् आहृतं स्यात्. कार्यं नाम किं? तत्र घटविषयकज्ञानम्. एवञ्च सः अंशः उपनीतभानम् इत्युच्यते. अवगतं वा? घटाभावः इत्यत्र तत्र घट केवलं घटविषयकज्ञानं विद्यते किल, सः अंशः उपनीतभानम्. यथा प्रत्यभिज्ञात्मके, एवञ्च इदं ज्ञानं प्रत्यभिज्ञात्मकं ज्ञानम् इत्युच्यते. यस्मिन् ज्ञाने, यस्मिन् प्रत्यक्षज्ञाने कश्चन अंशः, ज्ञानविषयीभूतः अंशः तत्र सर्वथा न सिद्धः, परन्तु केनापि कारणेन उपनीततया सः भासते, तस्य भानं भवति. तदानीं तादृशज्ञानं किमित्युच्यते? प्रत्यभिज्ञात्मकं ज्ञानम्. अवगतं वा? अन्यदपि विद्यते, स्वयं देवदत्तः इति प्रसिद्धं विद्यते. तद् वेदान्तेषु वयं शृणुमः. सः इत्युक्ते 10 वर्षेभ्यः प्राक् काश्यां देवदत्तं दृष्टवान्. तदानीं सः युवा आसीत्, काश्याम् आसीत्. एवञ्च
स्थलं किं काशी कालः कः इत्युक्ते दशवर्षेभ्यः प्राक् 2014 मध्ये दृष्टवान् एवञ्च सः देवदत्तः तद्देश तत्कालावच्छिन्नः देवदत्तः इदानीं तावत् 2024 मध्ये पश्यति अयम् इति वदति इदानीम् इदं शब्दवाच्यः देवदत्तः एतद्देश एतत्कालावच्छिन्नः एतद्देशः नाम चेन्नै देशः एतत्कालः नाम 2024 एतद्देश एतत्कालावच्छिन्नः देवदत्तः एवञ्च सः इति शब्दस्य काशीस्थः 2014 कालीनः देवदत्तः इदं शब्दस्य 2024 कालीनः चेन्नैस्थः देवदत्तः उभावपि भिन्नौ एव किल तत्र तावत् विशेषणं भिन्नम् अत्र विशेषणं भिन्नं परन्तु इदानीं सोऽयम् इति वदामः तत्र उभयोः अपि शब्दयोः पदयोः समानाधिकरणे विद्यते समानविभक्त्यन्तत्वं विद्यते यदि समानविभक्त्यन्तत्वं तर्हि समानाधिकरणं स्यात् तर्हि उभयोः अपि शब्दयोः एकार्थप्रतिपादकत्वं सः इति शब्देन यः प्रतिपाद्यते स एव अयम् इति शब्देनापि प्रतिपाद्यते एवञ्च देवदत्तः एतत् सर्वमपि पदत्रयं तृतीयमपि समान अर्थवाचकम् एवं किल स्यात् परन्तु नैव घटते किल एक एव पदार्थः तद्देश तत्कालावच्छिन्नः अपि भवेत् स एव पदार्थः एतद्देशे एतत्कालावच्छिन्नः अपि भवेत् इति एतद् घटते वा न घटते इति प्रश्नः परन्तु अयं प्रयोगः लोके प्रसिद्धः विद्यते सर्वेपि एवं वदन्ति तर्हि तत्र किं वक्तव्यम् इत्युक्ते वेदान्तिनः किं वदन्ति इत्युक्ते तत्र विद्यमानविशेषणांशत्यागः एवञ्च तद्देश तत्कालरूप अंशस्य त्यागः एतद्देशे एतत्कालरूपस्य अंशस्य च त्यागे तत्र अद्य परन्तु तद् अवच्छिन्नः यः पदार्थः सः समानः विशेषणत्यागेन उभयोः ऐक्यं भवति एतत् लोकव्यवहारे सिद्ध्यति तत्र पश्यतु तत्र सोऽयमिति वदामः किल इदानीम् अयं शब्दवाच्यः यः तत्र तावत् अयं शब्दवाच्यत्वेन एतद्देशे एतत्कालावच्छिन्नत्वं तावत् तत्र विद्यते वा न वा यदा तावत् अयं देवदत्तः निर्दिश्यते तदानीम् अयम् अस्य कालस्यापि प्रत्यक्षज्ञानविषयत्वम् अस्य कालस्य भवति प्रत्यक्षज्ञानविषयत्वम् अस्य देशस्यापि भवति सम्भवति वा न वा तदुभयं सम्भवति परन्तु सः इति वदामः किल पश्यतु इदानीं पुरतः यः विद्यते तमुद्दिश्य सः इति वदामः सः इत्युक्ते किं तत्र आवश्यकं तत् सः देशः सः कालः सः देशः गतः कुत्रापि अन्यत्र अस्ति स च कालः गतः तयोः कथं वा इदानीं भानम् अवगतं वा तर्हि अवगतं वा उपनीतत्वेन तयोः भानम् एवञ्च सः देशः इदानीम् अस्माभिः उपनीयते स च कालः उपनीयते अद नाम बुद्धिயில் கொண்டு வரோம் ஏன் கொண்டு வரோம் அப்படின்னு கேட்டானா சஹா அப்படின்றதுனால தச்சப்தேன விவக்ஷிதः स एव पदार्थः एवञ्च उपनीतत्वेन सः अंशः विद्यते एवञ्च तद्विषयकज्ञानम् इत्युक्ते काशीस्थत्वेन ज्ञानं 2024 वर्षस्थत्वेन ज्ञानं विद्यते किल तत् ज्ञानम् उपनीतं भानं किम् इत्युच्यते उपनीतभानम् एवञ्च सोऽयम् इत्यत्र सः इति शब्देन यत् ज्ञानं भवति तच्च प्रत्यभिज्ञात्मकं ज्ञानं ரீகால் பண்ணுறதுன்ற இல்லையா அதுதான் பிரத்யபிஜ்ஞாத்மகம் एतच्च तत्र एव घटो नास्ति इत्यत्रापि भवति अन्यः अंशः कः सुरभिचन्दनं मया प्रसङ्गात् एतत् सर्वं सुरभिचन्दनं मया तावत् तस्मिन् दिने तत्र सामान्यतया स्पष्टं प्रतिपद्यते इति विचिन्त्य योगी विषये उक्तं न केवलं योगी विषये अस्माकं विषये अपि भवति एतत् अवगतं वा उपनीतभानम् इति तावत् अस्माकमपि सम्भवति सुरभिचन्दनम् इत्युक्ते तत् चन्दनं पश्यति आपणे सुदूरे अस्ति चन्दनकाष्ठं पश्यति बहो कालात् पूर्वम् अथवा पूर्वस्मिन् दिने तावत् तदेव चन्दनम् आदाय आघ्राय तत् सुरभि विद्यते चन्दनम् इति ज्ञातवान् द्वितीयदिने तृतीयदिने वा आगच्छति
आपणे केवलं चन्द्रकाष्ठं पश्यति तावदेव तत् चन्द्रकाष्ठं दृष्ट्वा एतत् चन्दनं सुरभि इति वदति सुरभि इत्युक्ते गन्धवत् इत्यर्थः अवगतं वा सुगन्धवत् इत्यर्थः सुगन्धविशिष्टम् इत्यर्थः इदानीं पश्यतु सः सुदूरे पश्यति द्वितीयदिने न गृहीतवान् न वा जिघ्रति तत् परन्तु सुरभिचन्दनम् इति वदति इदानीं चन्दनम् इति ज्ञानं तस्य आसीत् किल तच्च ज्ञानं प्रत्यक्षं यतः चक्षुरिन्द्रियस्य चन्द्रकाष्ठस्य च इन्द्रियार्थसन्निकर्षः जातः तेन प्रत्यक्षज्ञानं भवति सुरभि इति परन्तु चन्दनमिति सुरभि इति उक्तवान् किल तत् सुरभि गन्धविशिष्टमेव तत् इति कथं वा एतत् ज्ञानं जातं यदि तादृशं ज्ञानम् अस्य प्रत्यक्षं स्यात् அந்த ஞானமும் பிரத்யக்ஷமாக இருக்கணும்னா तेन तावत् आघ्राणं कर्तव्यं परन्तु न कृतं परन्तु सुरभि इति वदति कथम् इति तदानीम् न घटते परन्तु सः परन्तु किम् इति अस्माकं व्यवहारः सुरभिचन्दनम् इति इदं ज्ञानं प्रत्यक्षम् इति व्यवहारः विद्यते इति कृत्वा शास्त्रविचारः நீ உடனே எனக்கு இல்லைடான்னு சொன்னால் என்னால் ஒன்றும் பண்ண முடியாது புரிஞ்சுதா சார் அப்படிலாம் ஒன்றும் இல்லை சார் அப்படின்னா ஏன்னா ஒரு சங்கர ஞானம்னு ஒரு ஞானத்தை ஒத்துக்கிறது ஒன்று அனுமதின்னு சொல்லு இல்லை உபமித்தின்னு சொல்லு இல்லை பிரத்யக்ஷம்னு சொல்லு புரிஞ்சுதா இதில் கொஞ்சம் மிக்சடாக ஒரு ஞானம் வந்தது அப்படின்னா தனித்தனி ஞானமாக தான் வச்சுக்கணும் அந்த மிக்சட் ஞானம்னு ஒரு பட்சம் வந்ததுன்னா அதில் இந்த அம்சம் பிரத்யக்ஷம் இந்த அம்சம் அனுமதி அப்படின்ற மாதிரி சொல்லியாகும் நீங்களாம் அப்படி தான் சொல்கிறீங்க இல்லையா இல்லையா அதனால தான் அவனை பார்க்க சொன்னாங்க அவன் அப்படியே பார்த்துட்டே இருக்கான் ஓகே அது தெரியும் இப்போ அதில் தான் சொன்னேன் இங்கே கிரந்தத்தை படி சொல்கிறேன் சரியா இங்கே சுரபி इति एवञ्च एतत् ज्ञानं तावत् उपनीतम् इदानीं सुरभि इति ज्ञानं जातं किल तत् ज्ञानं तावत् उपनीतभावं सुरभिचन्दनम् इत्यादि तद्वत् प्रकृते उपनीतक्रिया इति प्रयुक्तम् उपनीतक्रिया इत्युक्ते वस्तुतः क्रियाविषयकज्ञानमस्य न ज्ञातम् उपनीतविषये प्रत्यक्षत्वेन एव व्यवहारः विद्यते सुरभिचन्दनम् इति प्रत्यक्षज्ञानं सुरभ्यंशेपि तत्र घटाभावः इत्यत्रापि घटांशेपि किमिति प्रत्यक्षत्वेन एव या அது இன்னொரு உதாரணம் என்ன சுரபிச்சந்திரன் சோயம் எல்லாமே अत्र इति नाम पुरुषराम उपनीतं प्रसंगात् उपनीत भानम् अत्र उपनीतस्य ज्ञातस्य भानं ज्ञातस्य इत्युक्ते पूर्वं बहुकालात् पूर्वं ज्ञातस्य पदार्थस्य ज्ञानम् उपनीत भानं विषयिता इत्युक्ते विषयः अस्य अस्ति इति विषयी नाम ज्ञानं ज्ञाने यः धर्मः सः विषयिता एवञ्च अवगतं वा एवञ्च ज्ञातस्य भानं विषयिता इति विग्रहः अत्र अयं विशेषः अवधार्यः इदम् उपनीतभानं प्रत्यक्षे एव तिष्ठति न तु अनुमित्यादावपि अनुमित्यादिषु अपि उपनीतभानं न भवति इति एकस्मिन् ग्रन्थे विद्यते लौकिक अलौकिक उभय सन्निकर्षजन्यं ज्ञानम् इति अन्यः एवं वदति उपनीतभावम् इत्यस्य विवरणम् अन्यथा अन्यस्मिन् ग्रन्थे इदं तावत् तत्र ग्रन्थेषु तैस्तैः शास्त्रकारैः ग्रन्थकारैः एकमेव पदम् एकः एव विषयः भिन्नभिन्नशब्दैः व्याख्यातः स्यात् किल तत्सर्वं सङ्गृह्यते अत्र अन्यः किं वदति लौकिकालौकिक उभय सन्निकर्षजन्यं ज्ञानं किं जातम् इत्युक्ते इदानीं चन्दनं तावत् लौकिकं विद्यते सुरभिपदार्थः तावत् अलौकिकः विद्यते एवञ्च इदानीम् अस्य किं जातं साक्षात् चन्दनस्य अस्य चक्षुरिन्द्रियस्य च सन्निकर्षः जातः तेन चन्दनमिति ज्ञानं जातं सुरभिपदार्थः विद्यते किल सः तावत् अलौकिकः இவனா புத்தினால் கொண்டு வந்து ஒரு பொருளை நிற்க வச்சு அப்படின்னு மூந்த பார்த்த மாதிரி மூந்து பார்த்து வாசனம் கொண்டு வந்தாங்க புரிஞ்சுதா சஹ சுரபி பதார்த்தः अलौकिकः लौकिकः पदार्थः किं चन्दनम् अलौकिकः पदार्थः सुरभिपदार्थः
लौकिक अलौकिक उभयसन्निकर्षः एवञ्च लौकिकेन चन्दनेन साकं सन्निकर्षः अलौकिकेन सुरभिपदार्थेन साकं सन्निकर्षः उभयसन्निकर्षजन्यं ज्ञानं वा तर्हि इदं ज्ञानं किं प्रत्यक्षज्ञानमेव நீ அங்கே தான் கவனிக்கணும் புரிஞ்சுதா நீ ஞானம் அந்த பதார்த்தத்தை இவன் கொண்டு வந்துட்டான்டா கொண்டு வந்த பதார்த்தத்தை மூந்து பார்த்தான்டான்னு சொல்லணும் நீ என்ன சிரிக்கிற பந்திக்கு தானே அர்த்தம் लौकिक अलौकिक उभय सन्निकर्ष जन्यं ज्ञानं यथा सुरभिचन्दनम् इति प्रत्यक्षम् उपनीतभानं भवति उपनीतभानं किमिति भवति प्रत्यक्षं भवति उपनीतभानं तावत् किं प्रत्यक्षम् अनुमितिः उपमितिः शाब्दः उपनीतम् इति तथा न स्वीक्रियते प्रत्यक्षेव अन्तः तच्च सौरभ्यंशे अलौकिक सन्निकर्षः நான் சொன்னது கரெக்டாக எடுத்தா सौरभ्यंशे मास्तु सुरभ्यंशेने சொல்லிக்கலாம் அதான் சௌரபாம்சேன சுரभ्यंशेने சொல்லிக்கலாம் ஏன் அந்த சப்தம் போட்டான்னு பார்க்கணும் सौरभ्यांशे अलौकिक सन्निकर्षः चन्दनांशे लौकिक सन्निकर्षश्च एतद् उभाभ्यां जन्यते इति बोध्यम् अत्र उपनीतस्य भानं यत्र तत् इति व्युत्पत्तिः द्रष्टव्या यत् उपनीतस्य भानं यत्र तत् उपनीतभानம்னு எப்படி சொல்றாங்க அப்படினா என்ன அர்த்தம் இது வெச்சுக்கணும் நான் சொல்றேன் यस्मिन् प्रत्यक्षे प्रत्यक्ष ज्ञान विशेषः यस्मिन् प्रत्यक्षे उपनीतस्य पदार्थस्य उपनीतः नाम सुरभि पदार्थः उपनीतः उपनीत पदार्थ विषयकं ज्ञानं भवति तदेव ज्ञानं किमिति उच्यते उपनीतभानं यन्त्रमा विवरणं मन्नारे நீ உன்னை என்ன தெரியுமா சொல்லுதா இவன் पदार्थः न उपनीतः ज्ञानमेव उपनीतं वा बुद्धिस्थ पदार्थ அவனுக்காக தான்டா அது இல்லடா இந்த விவரணம் பண்றதே அவனுக்காக தான் உபநீதம் தத்து பானம் உபநீதம் தத்து பானம் அவன் சொல்லிடுவான் கரெக்டாடா பானம் தான் உபநீதம்வான் இவனுக்காக வேணா என்ன பண்ணிருக்காருன்னா உபநீதஸ்ய பானம் उपनीत विषयक भानम यत्र तत् पदार्थ எதுக்கு சார் ஞானமே போறாங்க போட்டுருக்காரு அப்போ எத்திர எதுக்கு போட்டால் அது அபேதான்மையும் சொல்லிட்டோம் சாமானிய விசேஷையோ அபேதான்மை அதை சமுத்திர ராகோஷிராக இருக்கு நீ என்ன கேள்வி கேட்குறேன்னு எனக்கு தெரியும் அவளுக்கு தெரியுமான்னு தெரியல எனக்கு அவன் என்ன கேட்குறான்டா ஞானத்தையே தானே பிரத்யக்ஷ ஞானத்தையே தானே நீ வந்து உபநீதம்னு சொல்ல போகிற அப்போ இங்கே வந்து ஏன் சார் வந்து எத்திரான்னு சப்தம் வச்சுருக்குன்னு கேட்குறான் புரிஞ்சுதா அவனுக்கு அப்போ நீ எப்படி உபநீதஸ்ய பானம் உபநீத பானம்னு பானபரத்தையா என்ன சொல்கிறான் உபநீதஸ்யான்னு ஷஷ்டி போட்டது உங்கள் மொத்தம் நீங்கள் போட்டுன்னு போங்க அதை பற்றி எனக்கு கவலை இல்லை உபநீத பதார்த்த விஷேகமான ஞானம் அது வரைக்கும் சரி நான் என்ன சொல்ல போகிறேன் உபநீதம் ச தத்து பானம் ச அப்படின்னு நான் சொல்ல போகிறேன் அவன் சொல்கிறான் நான் சொல்லலை அவன் சொல்கிறான் நீங்கள் ஏன் சார் எத்தனை போட்டிங்கன்னு அவன் கேட்குறான் கரெக்டாடா அதுக்கு ஒரு சின்ன ஒரு இருக்குது ரெண்டு சொல்லலாம் இப்போ நான் இப்போ சொல்லும்போது எனக்கு இன்னொன்று ஞாபகம் என்னன்னா இதானீம் யத் ஞானம் किं ज्ञानम् अधिकृत्य अस्माभिः इदानीं विव्रियते इत्युक्ते घटाभावः इति एतद्विषयकं ज्ञानं सुरभिचन्दनम् इति एतद्विषयकं ज्ञानं सोऽयं देवदत्तः इति एतद्विषयकं ज्ञानम् अस्मिन् ज्ञाने अंशद्वयं विद्यते एवञ्च यद्यपि ज्ञानं तत्र तस्मिन्नेव ज्ञाने एकः अंशः प्रत्यक्षरूपः विद्यते अन्यः अंशः एव उपनीतरूपः विद्यते एवञ्च उपनीतज्ञानम् इति सम्पूर्णज्ञानं ज्ञानविषये वयम् उपनीतभानम् इति वदामः पश्यतु सम्यक् पश्यतु चन्दनांशे तावत् इन्द्रियार्थसन्निकर्षः अस्ति सुरभ्यंशे तावत् इन्द्रियार्थसन्निकर्षः नास्ति
इत्युक्ते लौकिक नास्ति इति सः हसति इत्युक्ते लौकिक इन्द्रियार्थसन्निकर्षः नास्ति अलौकिक तथा न वक्तव्यम् इन्द्रिय अलौकिकार्थसन्निकर्षः अस्ति इन्द्रिय अलौकिकार्थसन्निकर्षः अस्ति सत्यम् இல்லடா இந்திரிய अलौकिकार्थ अर्थः तावत् अलौकिकः அங்கே அன்வயிக்க பண்ணுற காசம் கேட்டுகிட்டே இருந்தால் கொஞ்சம் கொஞ்சமாக இது வரும் इदानीं पश्यतु उपनीतभानम् इति अस्माकं सम्पूर्णस्य ज्ञानस्य व्यवहारः इष्टः अत एव यत्र इति उक्तं यत्र यस्मिन् ज्ञाने तच्च ज्ञानं किं रूपम् ओय् चन्दनविषयकं ज्ञानं न केवलं सुरभिविषयकं ज्ञानमपि न सुरभिचन्दनमिति एतद् विषयकं ज्ञानं एवञ्च अस्मिन् ज्ञाने उपनीतस्य भानं यत्र अवगतं वा इदानीं सङ्गतं विद्यते अस्मिन् ग्रन्थे एतद् ग्रन्थानुरूप्यम् उपनीतं नाम ज्ञानलक्षणसन्निकर्षेण ज्ञातम् इदानीं पश्यतु इतः पूर्वं तावत् उपनीतभानमिति उपनीतशब्दः अर्थपरतया उक्तः तादृश अर्थविषयकज्ञानं यत्र इति समूह उभयपदार्थविषयकज्ञानं स्वीकर्तव्यम् उपनीतम् इत्युक्ते ज्ञानलक्षणसन्निकर्षेण ज्ञातम् एवञ्च सन्निकर्षः इदानीं पश्यतु ज्ञानलक्षणसन्निकर्षः इत्युक्ते अस्य शब्दस्येव प्रायः अयं व्यवहारः भवच्छास्त्रे न स्यात् इत्युक्ते अस्य घ्राणेन्द्रियस्य सुरभिपदार्थेन साकं तत्र सुरभिपदार्थनिष्ठसौरभ किं गन्धांशेन साकं सन्निकर्षः जातः कीदृशः इत्युक्ते ज्ञानलक्षणसन्निकर्षेण ज्ञातं ज्ञानलक्षणसन्निकर्षः किम् एतत् ज्ञानलक्षणसन्निकर्षः एवञ्च अस्य घ्राणेन्द्रियस्य तस्य गन्धांशस्य च सन्निकर्षः कीदृशः ज्ञानलक्षणः सन्निकर्षः ज्ञानमूलकः सन्निकर्षः इत्युक्ते पूर्वमेव सः पदार्थः ज्ञातः किल एवं पदार्थस्य ज्ञातत्वात् तादृशपदार्थविषयकज्ञानं जातम् एवञ्च यत् ज्ञानं जातं तत् ज्ञानम् आदाय तेन पदार्थेन साकं सन्निकर्षः इत्युक्ते केभ्यश्चित् दिनेभ्यः प्राक् अस्य आत्मनः किञ्चित् ज्ञानं जातं तस्मिन् ज्ञाने सः गन्धांशः विषयः स्यात् एवञ्च तादृशगन्धविषयकज्ञानं तत् ज्ञानमादाय इदानीं किं सः गन्धपदार्थः अपि आनीतः किं कारणं किमर्थं तत् ज्ञानमत्र आनीतम् इति पृष्टे तस्मिन् ज्ञाने यः गन्धः विषयः तस्य गन्धस्य तावत् अनेन चन्दनकाष्ठेन साकं समवायसम्बन्धः अस्ति इति कृत्वा एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति कारणात् यदा वा तत्र गुणिनः गुणविशिष्टस्य अस्य गुणसमवेतस्य अस्य चन्दनकाष्ठस्य ज्ञानं तदानीं तत्सम्बन्धस्य कस्य गन्धपदार्थस्यापि अत्र आनयनं केन आनीतं ज्ञानेन आनीतम् एवञ्च ज्ञानलक्षणसन्निकर्षः तेन शब्दः भिन्नः इतः पूर्वं तावत् अलौकिकः इति उक्तम् इदानीं तावत् ज्ञानलक्षणसन्निकर्षः सन्निकर्षांशे विवरणं क्रियते तावदेव सः यदि पदार्थः आनीतः तर्हि अयं सन्निकर्षः कीदृशः इति पृच्छेत् किल अयं च नूतनः तावत् वास्तविकसन्निकर्षः न ज्ञानलक्षणसन्निकर्षः इति उच्यते तावत् நீ ஒரு அம்சத்திலும் கேள்வி கேட்பியடா அதுக்காக உங்கள் சாஸ்திரத்தில் கிடையாது இது ज्ञानलक्षणसन्निकर्षेण ज्ञातम् इत्युक्ते ज्ञानविषयीभूतम् इत्युक्ते कः सुरभि इति पदार्थः यथा उपनीतं विशेषणतया एव भासते मानसे तु नायं नियमः इत्यादि एंगो சொல்றார் उपनीतं विशेषणतया एव भासते मानसे उपनीतपदार्थः कः अत्र अलौकिकपदार्थः सुरभिपदार्थः सः कथं भासते विशेषणतया भासते कुत्र प्रकृते तावत् चन्दनं प्रति विशेषणतया सुरभिपदार्थः भासते सोऽयम् इत्यत्र अयं पदार्थम् इदं पदार्थं प्रति
तत्पदार्थः विशेषणतया भासते இன்னொரு உதாரணம் என்ன மூணாவது घटाभावः घटप्रतियोगिकः अभावः इति उपनीतं विशेषणतया भासते मानसे अब வேற ஏதோ நியாயம் நியமகன் வேற ஏதோ போறாரு நான் விட்டுறேன் இப்போ उपनीत शब्द இப்போ उपनीत क्रिया विद्यते एवं रीत्या क्रिया अपि उपनीता भवेत् किल यदा क्रिया उपनीता भवति तदानीं तद्विषयेपि किं भवितुमर्हति लिट् लकारस्य लिट् दान पातुंड्रुकों हाँ प्राप्तिः भवेत् किल केटा अदान इदानीं न पचति परन्तु पूर्वं क्रियं पपाच तदिदानीं अत्र उपनीत आनन्दविषयः तर्हि इदानीं पचति इति प्रयोगः स्यात् किल उपनीतक्रियायां किं न यथाश्रुतप्रत्यक्षविषयत्वस्य अभावेन इदानीं प्रश्नः कः उपनीतक्रिया विद्यते उपनीतक्रियाविषयेपि पपाच इति प्रयोगः भवेत् किल इति प्रश्नः ரொம்ப சிரிக்கிறான் சம கேள்வி वदति सः तत्र किं वदति उपनीतक्रियाविषये पूर्वम् उक्तस्य परोक्षत्वस्य अभावात् पश्यतु परोक्षत्वम् इति एकः अंशः विद्यते किल तस्य स्वेच्छया ते लक्षणं कथयन्ति तादृशलक्षणस्वीकारे लिट् लकारस्य किं प्रयोगः स्यात् तच्च न इष्टम् अतः इदमेव परोक्षत्वम् इति लक्षणं कथयति उपनीत इदानीं पश्यतु उपनीतक्रियायां किम् अस्ति इत्युक्ते या क्रिया इदानीम् उपनीता विद्यते सा क्रिया तावत् भूतकालीना परो तद्वत् मया न प्रत्यक्षीकृता अलौकिकक्रियया साकमेव मम सन्निकर्षः एवञ्च परोक्षत्वं तस्यां विद्यते किञ्च अनद्यतनत्वमपि विद्यते एवञ्च तां क्रियामुद्दिश्य तत्क्रिया निर्देशसमये पपाच इति लिट् इत्यस्य प्रयोगापत्तिः केटा पुरुजिदा सत्यं परन्तु मया किं लक्षणं प्रणीतं साक्षात् करोमि इत्येतादृशविषयताशाली ज्ञान अविषयत्वं यदि स्यात् तर्हि तत् पर्याप्तम् इदानीं पश्यतु इदानीं यद्यपि क्रिया क्या उपनीता काचन क्रिया अलौकिकक्रिया विद्यते तादृशक्रियया साकं ज्ञानलक्षणसन्निकर्षः मम विद्यते तथापि साक्षात् करोमि इति एतादृशं किञ्चित् विलक्षणं ज्ञानम् एतद् भिन्नं तादृशज्ञानविषयत्वम् अस्यां क्रियायाम् अस्ति वा तर्हि तत् परोक्षमेव अवगतं वा साक्षात् करोमि इत्येतादृश विषयताशाली ज्ञान अविषयत्वं कुत्र विद्यते उपनीतक्रियायां विद्यते यद्यपि नांगे उपनीतत्वम् उण्डु ज्ञानलक्षणसन्निकर्षम् उण्डु आना साक्षात् करोमि इत्येतादृश विषयताज्ञाली ज्ञानविषयत्वम् इरुक्कादु अविषयत्वम् इरुक्कु पुरिஞ்சுதா அப்படி மயிரழ அப்படி மாற்றி போட்டு புரிஞ்சுதாரா இது ரெண்டும் உண்டு ஆனால் அது கிடையாது ஏன்னா என்ன சிரிக்கிற வராது அவள் லோகத்தில் நீ மட்டும் சிரிக்கிறா வரும் பாரு இப்போ இந்த பங்கி பாரு என்ன என்னடா அது யதாஸ்ருத பிரத்யக்ஷ விஷயத்வஸ்ய यथाश्रुत प्रत्यक्ष विषयत्वम एनदु साक्षात् करोमि इत्येतादृश विषयताशाली ज्ञानमेव यथाश्रुत प्रत्यक्षम ज्ञान अविषयत्वम इत्युक्ते प्रत्यक्ष अविषयत्वस्य उपनीत क्रियायाम् अभावेन तत्र पपाच इत्यादि प्रयोग अनुपपत्तिः अत आह साक्षात् करोमि अप तद् व्यावृत्त சரியாயிட்டா उपनिधस्थले तावत् प्रत्यक्षस्य व्यावृत्तये ஆமா அதுக்காக என்ன பண்ணார் ததர்த்த பரோட்சத்வस्य व्यावृत्तये ஆமா साक्षात् करोमिன்னு சொன்னார் साक्षात् करोमि इत्येतत् प्रतीति साक्षिक लौकिक विषयत्व अभाववत्वम् इत्यर्थः ஏய் மாற்றி சொல்கிறேன்டா அது சொன்னது கரெக்டு தான் சமன்வயம் சரியா ஆகலை சமன்வயம் எப்படின்னா சமன்வயம் இங்கே பாருங்க அது ஏவம் வக்தவியம்
वस्तुतः देवदत्तः पपाच समन्वயம் இப்படி இந்த பங்கி அனுரோதேன விஷயம்லாம் கரெக்டு, அன்வயத்தில் இன்னும் கொஞ்சம் சரி பண்ணல. இப்படி சொன்னால் தான் சரியாகும். தேவதத்தः पपाच एवञ्च तां सा पाकक्रिया तावत् मम परोक्षभूता एव भूतकालीना एव अनद्यतनक्रिया एव तत् साधु, परन्तु तां सा एव क्रिया इदानीम् उपनीयते. यदा सा क्रिया उपनीयते तदानीं किं भवति? तदानीं प्रत्यक्षत्वं भवति किल. यदि तदानीं प्रत्यक्षं भवति तर्हि किं भवति? पचति इति प्रयोगः भवति, पपाच इति प्रयोगः न भवति किल. அப்படி வரணும். அப்போ என்ன சொன்னார்னா साक्षात् करोमि इति यद्यपि इयं क्रिया उपनीता सा एव क्रिया इदानीम् उपनीता विद्यते. एवञ्च तया साकं मम तावत् अलौकिकसन्निकर्षः विद्यते, मम उपनीतभानं भवति. तथापि अस्यां क्रियायाम् अस्याम् इत्युक्ते उभयोः साम्यं समत्वं भवतु. सा एव क्रिया इदानीम् उपनीता विद्यते. तस्यां अस्यां वा भवतु तस्यां वा भवतु, तस्यां क्रियायां साक्षात् करोमि इत्येतादृशविषयताशाली ज्ञानविषयत्वं नास्ति इति कारणात् परोक्षत्वं सिद्ध्यति एव. परोक्षत्वस्य सिद्धत्वात् लिट् लकारः भवत्येव. புரிஞ்சுதா? அதனால் வந்து விஷயம்லாம் கரெக்டாக அந்த தேரை கொண்டு போய் ஏற்ற இடம் கரெக்டாக இருக்கும். இப்போ கரெக்டாகிடுச்சு. சரியா தான்? சந்தேகமா? சரி. உக்தஸ்தலே பிரத்யக்ஷ விஷயதா சத்வேபி, இந்த உக்தஸ்தலே இப்போ அதோடு சேர்த்துக்கணும். குத்திர உக்தஸ்தலேன்னா என்ன? இப்போ நாம் சொன்னக்கூட உபநீத கிரியா விஷயே பிரத்யக்ஷ விஷயதா சத்வேபி तादृश विलक्षण विषयत्व अभाववत्वम अक्षुण्णम. उपनीतत्व नांगे एल्लामे ओत्तुकोंडा उपनीतत्व विद्यते, ज्ञानलक्षण सन्निकर्षः विद्यते, परन्तु साक्षात् करोमि इति ज्ञान विषयत्वं नास्ति. तस्मात् अक्षुण्णम इति न तदनुपपत्तिः, तदनुपपत्तिः इति न उपपद्यते एव. प्रत्यक्षं तादृश शब्द प्रयोक्तुः ग्राह्यं. प्रत्यक्षं नाम किम् इत्युक्ते तादृश शब्द प्रयोक्तुः यत् ग्राह्यं विद्यते तत् प्रत्यक्षं. यः पपाच इति प्रयुङ्क्ते यः स एव किं शब्द प्रयोक्ता, तद् ग्राह्यं यदि स्यात् तर्हि तत् प्रत्यक्षं. तद्ग्राह्यं किं विद्यते? पचति इत्यत्र एव पचति इति देवदत्तः प्रयुङ्क्ते. पचति इत्यत्र देवदत्तः एव शब्दप्रयोक्ता, तस्य तद्ग्राह्यं विद्यते, ग्राह्या विद्यते सा क्रिया. उपनीतक्रियायां तावत् तद्ग्राह्या नास्ति इति कारणात् तत्र प्रत्यक्षत्वं नास्ति. कथम् इत्युक्ते प्रत्यक्षत्वस्य अभावादेव उपनीत इति एकः शब्दः अस्माभिः प्रयुज्यते. यदि என்னடா நீங்க सम्पूर्ण एकं ज्ञानं विद्यते, तत्र एकः अंशः एवं विद्यते. என்ன சொல்லி திருப்பி ஆன்ற நீங்க அங்கே கரெக்டாக தான் இருக்கும். நாங்கள் புரிஞ்சுதா? அதனால தானே எத்தனை சப்தமே போட்டோம். प्रत्यक्षं नाम किम् इत्युक्ते तादृश शब्दप्रयोक्तुः ग्राह्यं यत् तदेव प्रत्यक्षम् इत्युच्यते. एवं च उपनीतविषये शब्दप्रयोक्तुः ग्राह्यं नासीत्. அப்படியே போட்டலாம். ஏன்னா இதுக்கு மேலே கிராஹ்யம் நாம கிம்னு கேட்கணும். கிம் நாம கிராஹ்யத்துவம்னு போகணும். அதான் வேணாண்டா, அப்படியே முடிச்சுக்கலாம். दशमस्त्वमसि इत्यादौ शब्दादपि अपरोक्षज्ञानस्य दृष्टत्वेन शब्दजन्य तादृशज्ञान विषय इंद्रिय असंबंधक्रियायां लिड् अनुपपत्तिः इति चेत् न तत्रापि शाब्दज्ञान सागर திருப்பி டைம் எடுத்து அப்புறம் நாளைக்கு நடத்துறேன்.